अभिवादये अहमस्मि नारायण दत्तमिश्रः। अत्र भवतां स्वागतम्। एतस्मिन् डीडी न्यूज़ वार्ता प्रसारणे तावत् प्रमुखाः वार्ताः। मुख्य सचिवानां चतुर्थ राष्ट्रीय सम्मेलनस्य अध्यक्षतां कुर्यात् प्रधानमन्त्री नरेन्द्र मोदी। केन्द्र राज्य प्रशासनयोः मध्ये सहभागिता सहमेलनं सम्मेलनस्य तावत् मुख्यमुद्देश्यम्। लोकसभायाम् अद्य चर्चापरस्य द्वितीयदिनस्य अपि तत्र प्रवर्तनं, यत्र संविधानविषये भवेत् चर्चा। प्रधानमन्त्री नरेन्द्र मोदी चर्चाक्रमं प्रवर्धयन् सम्बद्धं प्रत्युत्तरणमपि कुर्यात्। गृहमन्त्री अमित शाहः अद्य प्रभृति छत्तीसगढ़ राज्यस्य त्रिदिवसीय यात्रायां नक्सल प्रभावित क्षेत्राणां यात्रां कुर्यात्। अथ सुरक्षा शांति संबद्धेषु कार्यक्रमेषु भवेदसौ तत्र सम्मिलितः। दिल्लीं समेत्य उत्तरभारते शीतलहरी प्रकोपः प्रवर्धितः। पञ्जाबराज्यस्य कतिपयभागेषु भीषण शीतप्रकोपपरा सञ्चेतना। तावत् पर्वतेषु हिमपातः समस्या प्रवर्धकः। अपि च ब्रिस्बेन् क्रिकेट निकष स्पर्धायां भारतेन पणकं विजित्य आदौ क्षेत्ररक्षणस्य किं वा कन्दुकक्षेपस्य कृतः निर्णयः। रवीन्द्र जडेजा, आकाशदीप इत्येतौ हि क्रीडकौ निश्चिते 11 क्रीडकान्विते समूहे तावत् स्तः सम्मिलितौ। तावत् साम्प्रतं वार्ताः विस्तृतीकृताः। प्रधानमन्त्री नरेन्द्र मोदी अद्य दिल्ल्यां मुख्य सचिवानां चतुर्थ राष्ट्रीय सम्मेलनस्य अध्यक्षतां कुर्यात्। सम्मेलनमेतत् केन्द्रराज्यप्रशासनयोः मध्ये सहभागिता समेधनदिशि महत्त्वपूर्णपदक्रमत्वेन भविष्यति। त्रिदिनात्मकस्य एतस्य सम्मेलनस्य विषयः अस्ति उद्यमिता, जीविका, कौशलसमेधनम् अथ जनसाङ्ख्यिकीय लाभांशलाभः इति। एतस्य व्यापकविषयस्य अन्तर्गतं विशेषतः 6 क्षेत्रेषु चर्चा भविष्यति। तावत् एतस्मिन् सम्मेलने प्रत्येकविषयस्य अन्तर्गतं राज्यानां, केन्द्रशासितप्रदेशानां सर्वोत्तमकार्यप्रणालीनामपि प्रस्तुतिः भवेत्, येन राज्येषु पारस्परिकशिक्षा प्रोत्साहिता स्यात्। चतुर्थे राष्ट्रीयसम्मेलने एतस्मिन् समेषां राज्यानां, केन्द्रशासितप्रदेशानां च मुख्यसचिवाः, वरिष्ठाधिकारिणः, क्षेत्रविशेषज्ञाः अथ अन्ये अपि गणमान्याः उपस्थिताः भवेयुः। लोकसभायाम् अद्य भारतीय संविधानस्य 75 वर्षाणां गौरवशाली यात्राम् अवलम्ब्य अनुवर्तमाना चर्चा अग्रे सारिता भवेत्। संसदि समाचर्यमाणायाः एतस्याः चतुर्दिवसीय चर्चायाः आरम्भिकं दिनद्वयं लोकसभायै सुनिश्चितमस्ति। एतदर्थमेव अद्य अर्थात् शनिवासरे विशेषसत्रम् आयोज्यमानमस्ति। तावत् लोकसभायाम् अद्य प्रधानमन्त्री नरेन्द्र मोदी चर्चाक्रमे प्रत्युत्तरं प्रदद्यात्। इतः पूर्वं गतदिने रक्षामन्त्री राजनाथ सिंहः चर्चाम् आरब्धवान्। तावत् राज्यसभायां संविधानविषये चर्चा सोमवासरे अथ मंगलवासरे जायेत। ह्यः प्रयागराजं सम्प्राप्तः प्रधानमन्त्री नरेन्द्र मोदी महाकुम्भस्य आयोजनपरां सज्जतां समीक्षितवान्। अथ एकां प्रदर्शनीमपि असौ तत्र अवलोकितवान्। सममेव प्रधानमन्त्री तत्र परिवहन स्वच्छता सुविधा सम्बद्धाः प्रायः 550 कोटिरूप्यकसम्मिताः अनेकाः विकासपरियोजनाः अपि उद्घाटितवान्। अत्रान्तरे प्रधानमन्त्री मोदी महाकुम्भस्य भव्यायोजनार्थम् अग्रिमशुभकामनाः सर्वेभ्यः प्रदत्तवान्। विशेषतया स्वच्छताकर्मिणां सेवाः तेन प्रशंसिताः। अथ महाकुम्भायोजनम् एकतायाः महायज्ञत्वेन अपि असौ प्रतिपादितवान्। रक्षामन्त्री राजनाथ सिंहः कांग्रेस दलपक्षतः संविधानस्य भावनायाः अनादरस्य, संविधानस्य अवमाननायाः च आरोपं विहितवान्। राजनाथ सिंहः अवदत् यत् कांग्रेस दलेन सर्वदा संविधानं स्वराजनीतिकहितसाधनार्थं प्रयुक्तम् इति। तेन आक्षिप्तं यत् केचन विपक्षनेतारः अद्यत्वे संविधानस्य प्रतिलिपिं पुटके गृहीत्वा भ्रमन्ति। तैः संविधानं पुटके संस्थाप्यैव परिभ्रमणं ज्ञातमस्ति इति। परं भाजपा इत्येतत् दलं तु सर्वदा संविधानस्य आदरं करोति इति। कांग्रेस के मित्रों ने अनेक मौके पर संविधान और संवैधानिक भावनाओं का निरादर किया है। कांग्रेस पार्टी ने
हमेशा संविधान को राजनीतिक हित साधने का एक माध्यम बनाया है और उसकी मूल भावना को तहस नहस करने का कांग्रेस ने काम किया है। विपक्ष के कई नेता संविधान की प्रति अपनी जेब में रखकर घूमते हैं। असल में उन्होंने बचपन से ही यही सीखा है। उन्होंने पीढ़ियों से अपने परिवार में संविधान को जेब में ही रखे थे। लेकिन अध्यक्ष महोदय, भारतीय जनता पार्टी संविधान को सिर माथे पर लगाती है। अपरत्र राज्यसभायां सभापतिना कृषकपुत्रे आरोपार्थम् अपमानार्थं च विपक्षः भर्त्सितः। असौ पीडितः दुःखितः च सन् विपक्षिसांसदान् आत्मचिन्तनार्थमपि परामृष्टवान्। The 16th of December 2024, finally I appeal to leader of the opposition to spare time to see me today in my chamber at 12:15. Thank you. किसान का बेटा हूँ, कमजोरी नहीं दिखाऊंगा, देश के लिए मर जाऊंगा, मिट जाऊंगा। आप लोग चिंतन नहीं करेंगे। 24 घंटे एक ही काम है कि किसान का बेटा यहाँ क्यों बैठा है। मैं आंखों से देख रहा हूँ, पीड़ा महसूस कर रहा हूँ। मेहरबानी कर कर दिल टटोलिए, मेहरबानी कर कर कुछ सोचिए। बांग्लादेशे हिन्दुसमुदाये अत्याचारादिकम् अभिलक्ष्य विदेशमन्त्री डॉक्टर एस् जयशङ्करः लोकसभायाम् उक्तवान् यत् भारतीयप्रशासनम् एतस्मिन् विषये सूक्ष्मेक्षिकया निरीक्षते इति। हिन्दुसमुदाये न कथमपि किमपि च अशोभनं कृत्यं सहिष्यते इत्यपि असौ सबलम् उद्घोषितवान्। पाकिस्तान विषये असौ अवदत् यत् भारतप्रशासनं स्वप्रतिवेशिभिः सह सौहार्दपूर्णसम्बन्धेषु विश्वासं करोति, परन्तु समीपस्थदेशैः विशेषतः पाकिस्तानदेशेन सह आतङ्कवादरहितवातावरणे वार्तालापः कर्तुं शक्येत इति। In terms of improving ties with Pakistan, like any other neighbor, we would like to have good ties. But like with any other neighbor, we would also like to have ties free of terrorism. So this has been the position of the government. We have made it very clear that it is for the Pakistani side to show that they are changing their behavior of the past and that if they don't, of course, there are implications for the relationship and for them. So I think the ball is very much in Pakistan's court in this regard. केन्द्रीय मंत्री ज्योतिरादित्य सिंधिया इत्यसौ विकसित भारतस्य आधारभूतसंरचनायाः दृष्टिविषये जनसञ्चारमाध्यमं सम्बोधयन् अवदत् यत् मोदी प्रशासनस्य 10 वर्षेषु अभूतपूर्वविकासः अभवत्। असौ अवदत् यत् एकस्य प्रतिवेदनस्य अनुसारम् आधारभूतसंरचनायां निवेशः सकलराष्ट्रियोत्पादस्य 3.5% अस्ति। तावत् 39-2030 यावत् एतस्य मानाङ्कनं 6.5% इत्येवं भविष्यति। एकः देशः एकं निर्वाचनम् इत्येतेन सम्बद्धं प्रस्तावितं विधेयकं केन्द्रीयमन्त्रिमण्डलीये समुपवेशने अभ्युपगतमस्ति। इतः पश्चात् तावत् अग्रिमे सप्ताहे विधेयकमेतत् संसत्पटले चर्चायाः पश्चात् सर्वतः अभ्युपगमनार्थम् उपस्थापयिष्यते। एतद् विधेयकमालक्ष्य सांसदः रविकिशन इत्यसौ उक्तवान् यत् एषः महत्त्वपूर्णनिर्णयः अस्ति यदि लक्ष्यं नागरिकधनसंरक्षणं मूलतः सिद्ध्येत्। तो वन नेशन वन इलेक्शन पर क्या कहें? ऐतिहासिक है, जनता के कई लाख करोड़ बचेंगे, समय बचेगा, ऐतिहासिक कदम होना चाहिए। कृषकान्दोलनेन सम्बद्धासु याचिकासु उच्चतमन्यायालये गतदिने वादश्रवणं जातं। तावत् उच्चतमन्यायालयेन सम्बद्धाः वरिष्ठाः निर्दिष्टाः यत् ते कृषकान् प्रदर्शनं कुत्रचित् अन्यत् कर्तुम् उत किञ्चित् कालं यावत् त्यक्तुं कथयेयुः। सममेव न्यायालयेन केन्द्र-पञ्जाब प्रशासनद्वयमपि आदिष्टं यत् खनौरीति सीमायाम् आमरणम् अनशनं कुर्वते कृषकनेत्रे जगजीत सिंह डब्बेवालाय सत्वरं पर्याप्तं चिकित्सासौविध्यं प्रापितं स्यात् इति। एतदतिरिच्य उच्चतमन्यायालयेन कृषकाः परामृष्टाः यत् ते निजप्रदर्शनं शान्तिपूर्णरीत्या समाचरन्तु इति।
गृहमन्त्री अमितशाहः अद्य प्रभृति त्रिदिवसीययात्रामुद्दिश्य छत्तीसगढराज्यं गच्छेत्। तत्रान्तरे असौ नक्सलप्रभावितानां क्षेत्राणामपि यात्रां कुर्यात् अथ नक्सलविरोध्यभियानाय गतिं प्रदद्यात्। एतदतिरिच्य अमितशाहः सोमवासरे बस्तर ओलम्पिक समापन समारोहे क्रीडकैः समं संवादं समाचर्य तेषाम् उत्साहम् अपि वर्धयिष्यते। जगदलपुरे नक्सलाभियानेषु वीरगतिं प्राप्तेभ्यः सैनिकेभ्यः श्रद्धाञ्जलिम् असौ तत्र प्रदद्यात् तथा तेषां परिजनान् अपि सम्मिलेत्। तत्रैव असौ जगदलपुरे सुरक्षास्थात्रस्य निरीक्षणम् अथ ग्रामविकासकार्याणां निरीक्षणमपि असौ युगपत् कुर्यात्। प्रसिद्ध अभिनेता अल्लू अर्जुन इत्यसौ तेलंगानोच्च न्यायालय पक्षतः प्रकरणे मध्यगतं मोचनादेशं प्राप्तवान्। इतः पूर्वम् अवरन् न्यायालयेन असौ 14 दिवसावधिके न्यायिके निगडने प्रेषयितुम् आदिष्टः आसीत्। तावत् तेलंगानोच्च न्यायालयेन प्रकरणगतान् सर्वान् तर्कान् श्रुत्वा एतत् सुनिश्चितं यत् अभिनेतुः निगडनाय न समुचितः आधारः अस्ति इति। ध्यातव्यमस्ति यत् डिसेम्बर् मासस्य 4 दिनाङ्के एकस्मिन् चलच्चित्रप्रदर्शनपरे प्राङ्गणे पुष्पा 2 इत्येतस्य चलच्चित्रस्य पूर्वप्रदर्शनक्रमे जाते अकस्मात् जनसम्मर्दनकारणात् महिलायाः एकस्याः मृत्युः अभवत्। अत एव अभिनेता अल्लू अर्जुन इत्यसौ निगडितः जातः आसीत्। साम्प्रतं क्रीडावार्ता। भारत ऑस्ट्रेलिया देशयोः मध्ये जायमानायाः क्रिकेट क्रीडायाः 5 निकषस्पर्धा समन्वितायाः शृङ्खलायाः तृतीयनिकषस्पर्धा अद्य प्रभृति ब्रिस्बेन् नगरस्य प्रसिद्धे गाबा क्रीडाङ्गणे आरब्धा अस्ति। एतस्यां हि तृतीयनिकषस्पर्धायां भारतीयदले परिवर्तनद्वयं जातं। रवीन्द्र जडेजा आकाशदीप इत्येतौ हि क्रीडकौ निश्चिते 11 क्रीडकान्विते समूहे सम्मिलितौ जातौ। साम्प्रतं भारतेन पणकं विजित्य क्षेत्ररक्षणस्य निर्णयः कृतः अस्ति। ऑस्ट्रेलिया दलेन तावत् स्वीयः प्रथमपर्यायः अपि आरब्धः, यः वृष्ट्या सम्प्रति बाधितः। भारतीयं दलं तावत् एतस्यां निकषस्पर्धायां जयं समर्ज्य शृङ्खलायाम् अग्रत्वम् आसादयितुं प्रयतेत। समः प्रयासः ऑस्ट्रेलिया दलेन अपि क्रियेत। इत्येतत् निधाय एषा निकषस्पर्धा दर्शकेभ्यः अत्यन्तं रुचिकरी अस्ति संवृत्ता। एतद् हि वार्ता संस्करणम् अधुना सम्पद्यते। अभिनववार्ताभिः सह पुनः उपस्थास्यामः। तावत् मङ्गलं भूयात्।